पंचदश सर्गः स वीक्षमाणस्तत्रस्तु मार्गमाणश्च मैथिलीम् अवेक्षमाणश्च मयीं सर्वां तामन्मवेञ्चद सन्तानकलदाभिश्च पादपैरुपशोभितां दिव्यगन्धरसोपेतां सर्वदा समलङ्कृतां तां समनन्दनसङ्काशां मृगपक्षिविरावितां हर्म्यप्रासादसंवादां कोकिलाकुलनिस्वनां काञ्चनोत्पलपद्माभिः वापीभिरुपशोभितां बह्वासनकुतोपेतां बहुभूमिगृहायुधां सर्वतुकुसुमैरम्यैः फलवद्भिश्च पादपैः पुष्पितानामशोकानां श्रिया सूर्योदयप्रभा प्रदीप्तामिव तत्रस्थो मारुति समुदेचर निष्पत्रशाखामिहगैः क्रियमाणामिवासगन् विनिष्पदद्भिः शतशः चित्रैः पुष्पावतंसकैः समूल पुष्परचितैः अशोकैः शोकनाशनैः पुष्पभारादिभारैः च स्पृशद्भिरिवमेदिनीं कर्णिकारैः कुसुमिदैः किंशुकैश्च सुपुष्पितैः स देशप्रभयादेशां प्रदीप्तैव सर्वदा पुन्नाका सप्तपर्णा च चम्पकोद्दालका सुधा विरुद्धमूला बहवः शोभन्ते स्म सुपुष्पिता शारकुम्भनिभा केचिदग्निशिखप्रभा नीलाञ्जननिभाकृचि तत्राशोका सहस्रशः नन्दनमिवदोद्यानं चित्रं चैत्ररथं यथा अधिवृत्तमिवाचिन्यं दिव्यं रम्य श्रियायुधं द्वितीयमेव चाकाशं पुष्पज्योतिर्गणायुधं पुष्परत्नशतैश्चित्रं पञ्चमं सागरं यथा सर्वतु पुष्पैर्निचितम् पादपैर्मधुगन्धिभिः नानानिनादैर्उद्यानं रम्यं मृगगणद्विजय अनेकगन्धप्रभं पुण्यगन्धं मनोहरं शैलेन्द्रमिव गन्धानं द्वितीयं गन्धमादनम् अश्वगवनिकायं तु तस्यां वानरपुङ्गव स ददर्शाविदूरस्थं चैत्यप्रासादमूर्जितं मध्ये स्तम्भसहस्रेण स्थितं कैलासपाण्डुरं प्रवालगदसोपानं तप्तकाञ्चनवेदिकं मुष्णन्तमिव चक्षुंषि द्योतमानमिव श्रिया निर्मलं पांशुभावत्वादुल्लिकन्नमिवाम्बरं ततो मलिनसंवेदां राक्षसीभिः समावृता सीता माता की जय। तदो मलिन संवेदां राक्षसीभिः समावृताम् उपवासकुशां दीनां निश्वसन्तीं पुनः पुनः ददर्श शुक्लपक्षादौ चन्द्ररेखामिवामलां मन्दप्रत्यायमानेन रूपेण रुचिरप्रभाविनद्दां धूमजालेन शिखामिव विभावसोऽपि तेनैकेन संविदां पृष्ठेनोत्तमवाससा सपङ्कामलङ्कारां विपद्मामिव पद्मिनीं पीडितां दुःखसन्दप्तां परीक्षीणां तपस्विनीं हेणाङ्कारकेणेव पीडितामिव रोहिणीमष्टपूर्णमुखीं दीनां कृशामानशनेन च शोकदानपरां दीनां नित्यं दुःखपराणां प्रियं जनमपश्यन्नीं पश्यन्नीं राक्षसीगणं स्वगणेन मृगीं हीनां श्वगणेनावृतामिव नीलनागाभयावेण्या जगनं गदेकया नीलया नीरदापायवनराजा महिमिव सुखाधां दुःखसन्दप्तां व्यसनानामकोविदां तां विलोक्य विशालाक्षीमधिकं मलिनां कृशां तर्कयामास सीतेति कारणैरुपपादिभिर्यमाणा तदा तेन रक्षसा कामरूपिणा यदा रूपा हि दृष्टा सा तदा रूपेयमङ्गना पूर्णचन्दाननां शुभ्रुं चारुवृत्तपयोदरां कुर्वतीं प्रभया देवीं सर्वावितिमिरादिशतां नीलकण्ठीं बिम्बोष्ठीं सुमध्यां सुप्रतिष्ठितां सीतां पद्मपलाशाक्षीं मन्मथस्य रथिं यदाष्टां सर्वस्य जगदा पूर्णचन्द्रप्रभामिव भूमौ सुतनुमासीनां नियतामिव तापसीं निःश्वासबहुलां भीरुम्भुजगेन्द्रवधूमिव शोकजालेन मता विततेन न राजतीं संसक्तां धूमजालेन शिखामिव विभावसो तां स्मृतिमिव सन्दिग्धां मृद्धिं निपतितामिव विहतामिव च श्रद्धामाशां प्रतिहतामिव सोपसर्गां यथा सिद्धिं बुद्धिं कलुषामिव भूतेनापवादेन कीर्तिं निपतितामिव रामोपरोधव्यथितां रक्षोगणनिपीडितां बलां मृगशावाचीं वीक्षमाणां तदस्तर बाष्पावो परिपूर्णेन कृष्णवक्राक्षिपक्ष्मणा वदनेन प्रसन्नेन निश्वसन्तीं पुनः पुनः तलपङ्कधरां दीनां मण्डनार्हाममण्डितां प्रभां नक्षत्रराजस्य कालमेघैवाविदां तस्य सन्निधिः बुद्धिस्तदासितां निरीक्ष्याम्नाया नाम योगेन विद्यां प्रशीतिलामिव दुःखेन वूदे सीतां हनुमानलङ्कृतां संस्कारेण दाहिनां वाचमर्थान्तरं गदा तां समीक्ष्य विशालाक्षीं राजपुत्रीमनिन्दितां तर्कयामास सीतेति कारणैरुपपादेन वैदेह्यानि चाङ्गेषु तदा रामो अन्वकीर्तयन् तानि आभरणजालानि गात्रशोभीन्यलक्षे सुकृतौ कर्णवेष्टौ च स्वदंष्टौ च सुसंस्थितौ मणिविद्रुमचित्राणि हस्तेष्वाभरणानि च श्यामानि च युक्तत्वा तथा संस्थावनन्ति च तान्येवैतानि मन्येऽहं यानि रामो अन्वकीर्तयन् तत्र यान्यवहीनानि तान्यहं नोपलक्ष्ये यान्यस्य नावहीनानि तानि मानि न संशयः पीतं कनकपट्टावं स्रस्तं तद्वसनं शुभमुत्तरीयं नगासक्तं तदा दृष्टं लवङ्गमे भूषणानि च मुख्यानि दृष्टानि धरणीतले अनयैवापविद्धानि
स्वनवन्ति महादिशैदं चिरगृहीतत्वावसनं क्लिष्टवत्तरं तदाप्यनूनं तद्वन्नं तदा श्रीमद्यते तृतीयं कनकवर्णाङ्गी रामस्य महिषी प्रिया प्रणष्टाभिसति यस्य मनसो न प्रणश्यति यं सायत्कृते रामश्चतुर्भिरिह तप्यते कारुण्येन नृशंसेन शोकेन मदनेन च श्रीप्रणष्टेरि कारुण्यादाश्रितेत्यादृशंस्यदः पत्नी नष्टेरि शोकेन प्रियेति मदनेन च अस्या देव्या यथा रूपमङ्गप्रत्यङ्गसौष्ठवं रामस्य चेता रूपं तस्येयमसि देशनास्या देव्या मनस्तस्मिन् तस्य चास्यां प्रतिष्ठितं तेनेयं स च धर्मात्मा मुहूर्तमपि जीवति दुष्करं गतवान् रामो हीनो यदनया प्रभुः धारयत्यात्मनो देहं न शोकेन वसीदति एवं सीता तथा दृष्ट्वा हृष्टपवनसम्भव जगामा मनसा रामं प्रशंस च तं प्रभुं श्रीमद् रामायणे वाल्मीकि आदि कवि सुंदरकांडे 15 सर्ग जानकी कांड स्मरणं जय जय राम राम हनुमत भगवान की जय सद्गुरुनाथ महाराज की जय हरे राम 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 हरे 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 कृष्ण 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 हरे हरे षोडश सर्गः प्रशस्य तु प्रशस्तव्यां सीतां तामरिपुङ्गवगुणाविरामं रामं च पुनश्चिन्तापरो भवदे समूर्तमिव द्वाप्ता बाष्पपर्याकुलेक्षण सीतामाश्रित्य तेजस्वी हनुमान् विललापः मान्यागुरुविनीतस्य लक्ष्मणस्य गुरुप्रिया यदि सीता हि दुःखाता कालो हि दुर्विक्रम रामस्य व्यवसायज्ञा लक्ष्मणस्य च धीमदनात्यं शुभ्यते देवी गङ्गे वचदागमे तुल्यशीलवयोवृत्तां तुल्यापि जनलक्षणां राघवो अर्हति वैदेहीं तं चेयमसि देक्षणा तां दृष्ट्वा नवहेमापां लोककान्दामिव श्रियं जगाम मनसा रामवचनं चेदमब्रवीत् अस्या हेतो विशालाक्ष हतो वाली महाबल रावण प्रतिमो वीरो वीर्ये कबन्धश्च निपातित विराटश्च हतसङ्गे राक्षसो भीमविक्रम वने रामेण विक्रम्य महेन्द्रेण वशम्बर चतुर्दशसहस्राणि रक्षसामेव कर्मणा निहतानि जनस्थाने शरैरग्निशिखोपमे करश्च निहतसङ्गे त्रिशिराश्च निपात्य दूषणश्च महातेज रामेण विजात्मना ऐश्वर्यवानराणां च दुर्लभं वालिपालितमस्या निमित्ते सुग्रीव प्राप्तवान् लोक विष्णुदः सागरश्च मया क्रान्त श्रीमान् नदनदीपदि अस्या हेतो विशालाक्ष पुरी च यं निरीक्षिता यदि रामसमुद्रान्तं मैदिनीं परिवर्तय अस्यागदे जगच्चापि युक्तमित्येवमेव राज्यं मातृषु लोकेषु सीतावाचनकर्मा च त्रैलोक्यराज्यं सकलं सीताया नाप्नुयात् कदा यं सा धर्मशीलस्य जनकस्य महात्मनः सुता मैथिलराजस्य सीता भर्तृदृढव्रता उत्थिता मेदिनीं विद्वान् क्षेत्रे हनमुखच्छदे पद्मरेणुनिभैकीर्णा शुभैकेदारभां सुभि विक्रान्तस्याद्यशीलस्य संयुगेश्वरिवर्तिन सुशान्त शरदस्तेषा ज्येष्ठा राज्ञो यशस्विनी धर्मस्य रामस्य हृदात्मन यं सा दयिता भार्या राक्षसी वशमागता सर्वान् भोगान् परित्यज्य भर्तृस्नेहबलात्कृता अचिन्तयित्वा कष्टानि प्रविष्टा निजनमनं सन्तुष्टा फलमूलेन भर्तृशुश्रूषणा पराया परामजते प्रीतिं वनेऽपि भवने यदा सेयं गणगवर्णाङ्गी नित्यं सुस्मितभाषिणी स ते यातनामेतामनर्तानामभागिनी इमां तु शीलसम्पन्नां द्रष्टुमिच्छति राघव रावणेन प्रमथितां प्रपामिव पिपास्द अस्यानूनं पुनर्लाभात् राघव प्रीतिमेश्वरी राजा राजपरिभ्रष्ट पुनः प्राप्येव मेदिनीं कामभोगे परित्यक्ता हीना बन्धुजनेन च धारयत्यात्मनो देहं तत्समागमकाङ्क्षिणी नैषा पश्यति राक्षसो नेमान् पुष्पफलद्रुमान् एकस्तहृदया नूनं राममेवानुपश्यति भक्तानाम परं नार्या शोभनं भूषणादपि एषा दयिता तेन शोभनार्हा न शोभते दुष्करं कुरुते रामो हीनो यदनया प्रभो धारयत्यात्मनो देहं न दुःखेनावसीदति मामसितकेशानां शतपत्रनिभेक्षणां सुखार्हां दुःखितां ज्ञात्वा ममापि वदितं मनक्षितिक्षमा पुष्करसन्निभेक्षणा या रक्षिता राघवलक्ष्मणाभ्यां सा राक्षसीभिर्विकृतेक्षणाभिः संरक्षते सम्प्रति वृक्षमूले हिमहतनलिनीव नष्टशोभा व्यसन परम्परया निपीड्यमाना सहचररहितेव चक्रवागी जनकसुधा कृपणां दशां प्रवन्ना अस्या हि पुष्पावनताग्रशागा शोकं दृढं वै जनयन्त्यशोकः हिमव्यपायेन च शीतरश्मि अभ्युत्थितोऽनेकसहस्ररश्मि इत्येवमर्थं कपिनोन्वेष सीतेयमित्येव तु जातबुद्धि संक्षिप्य तस्मिन् निशसादवृक्षे बलिहरिणामशमस्तरस्वित्या श्रीमद् रामायणे वाल्मीकि आदि कवि सुंदरकांडे षोडश सर्ग जानकी कांड स्मरणं जय जय राम राम हनुमत भगवान की जय सद्गुरुनाथ महाराज की जय हरे राम राम हरे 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 कृष्ण कृष्ण हरे हरे सप्तदश सर्गः तदा कुमुदखण्डाभो निर्मलं निर्मलोदय प्रजामनभश्चन्द्रो रजकामनभश्चन्द्रो हंसो नीलमिवोदकं साचिव्यमिव कुर्वन् सप्रभया निर्मलप्रभचन्द्रमा रश्मिभिः शीते शिशेवे पवनात्मजम्
सददर्श तदसीता पूर्णचन्दनिमानां शोकभारैवन्यस्तां भारैर्नावमिवाम्भसि दिदृक्षमाणो वैदेहीं हनुमान् मारुदात्मजा सददर्शा विदूरस्था राक्षसी घोरदर्शनायकाक्षि मेघकर्णां च कर्णप्रावरणां तदा अकर्णां शङ्कुकर्णां च मस्तकोच्छ्वासनासिकाम् अधिकायोत्तमागिं च तनु दीर्घशिरोदरां दुस्तकेशिं तथा केशिं केशकम्बलधारणीं लम्बकर्णललाटां च लम्बोदरपयोदरां लम्बोष्टिं चिबकोष्टिं च लम्बास्यां लम्बजानकां ह्रस्वां दीर्घां च कुब्जां च विकटां वामनं तदा कराणां मुक्तवक्तां च पिङ्गाक्षीं कृताननां विकटा पिङ्गला काली क्रोधना कलप्रिया कालाय समहाशूल कूटमुद्गरधारिणीः वराह मृगशार्दूलमहिषा च शिवामुगा गजोष्ट्रहय पादाश्च निकाटा शिरसोपरायकस्तैकपादाश्च करकर्ण्यश्वकर्णिकाः गोकर्णी हस्तिकर्णी च हरिकर्णी स्तुता परा अतिनासा च काश्चिच्च तिर्यङ्नासा नासिका कज्जसन्निभनासाश्च ललाटोच्छ्वासनासिकास्तिपादा महापाला गोपादा पादचुलिकातिमात्र शिरोग्रीमातिमात्र कुचोदरी अधिमात्रास्य नेत्रा च दीर्घजिह्वाननास्तदा झामुखी हस्तिमुखी गोमुखी सुकरीमुखी हयोष्ट्रकरवक्ता च राक्षसी घोरदर्शना शूलमुद्गरहस्ता च क्रोधना कलहप्रिया कराला धूम्रकेशिन्यो राक्षसयुगतानना पिबन्धि सरदम्पानं सुरा मांस सदा प्रिया मांसशोणितदिग्धाङ्गीं मांसशोणितभोजना ताददर्श कपिश्चेष्टो रोमहर्षणदर्शना कन्दवन्दमुपासीना परिवार्य वनस्पतिं तस्यादस्ताच्च तां देवीं राजपुत्रीमन्निन्दितां लक्षयामास लक्ष्मीवान् हनुमान् जनकात्मजां निष्प्रभां शोकसन्तप्तां मलसङ्कुलमूर्धजां क्षीर्णपुण्यां चितां भूमौ तारां निपतितामिव चारित्रव्यपदेशाढ्यां भर्तुदर्शनदुर्गदां भूषणैरुत्तमैहिनां भर्तवात्सल्यभूषितां राक्षसाधिपसमृद्धां बन्धुभिश्च विनाकृतां वियुतां सिंहसमृद्धां बद्धां गजवधूमिव चन्दनेकाम्बयोदान्ये शारदाब्दैरिवावृतां क्लिष्टरूपात्मसंस्पर्शादयुक्तामिव वल्लकीं सतां भर्तिहृदययुक्तामयुक्तां रक्षसां वशे अशोकनिकामध्ये शोकसागरमाप्लुतां ताभि पवितां ततः सग्रहामिव रोहिणीम् तदर्श हनुमान् तत्र लता मा कुसुमामिव सामलेन च दिग्धामिव पुषा शाप्यलङ्घनां मृणालीपङ्गदिग्देव विभाति च न भाति च मलिनेन तु वस्त्रेण परिक्लिष्टेन भामिनीं समृद्धामिव शावाक्षीं ददर्श हनुमान् कपिहितां देवीं दीनवदनां मदीनां भर्तृतेजसा रक्षितां स्वेन शीलेन सीतामसितलोचना तां दृष्ट्वा हनुमान् सीतां मृगशावनिपेक्षणां मृगकन्यामिव त्रस्तां ईक्षमाणां समन्ददत् हन्तीमिव निःश्वासैः वृक्षाने पल्लवधारण सङ्गातमिव शोकानां दुःखस्योर्मीमिवोत्थितां तां च मां सुविभक्ताङ्गिमिनाभरणशोभिनीं प्रहर्ष मथुलं लेभे मारुतिप्रेक्ष मैथिलीं हर्षजानु च सोषुणीतां दृष्ट्वा मदिरेक्षणामुमोच हनुमान् तत्र नमश्चक्रे च राघवं नमस्कृत्वा रामाय लक्ष्मणाय च वीर्यवान् सीता दर्शन संहृष्टो हनुमान् समृतो अभवत् त्याशे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे 17 सर्ग जानकी कान्त स्मरणं जय जय राम राम हनुमद् भगवान् की जय सद्गुरुनाथ महाराज की जय हरे राम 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 हरे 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 कृष्ण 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 हरे हरे अष्टादश सर्ग तथा विप्रेक्षमाणस्य वनं पुष्पिता पादभं विचिन्वतश्च वैदेहीं किञ्चित् शेषो निशाभवन् षडङ्गवेदविदुषां क्रतु प्रवरयाजिनां शुष्टाव ब्रह्मघोषांश्च विरात्रे ब्रह्मरक्षसा अधमङ्गलवादित्रैः शब्दैः श्रोत्रमनोहरैः प्राबोधित महाबाहुदशग्रीवो महाबलविबुध्यतु महाभागो राक्षसेन्द्र प्रतापवांस्त्रस्तमाल्यामरधरो वैदेहीं मन्वचिन्त्य वृषं नियुक्तः तस्यां च मदनेन मदोत्कटनतु तं राक्षसकामं शशाक् गुहितुं स सर्वाभरणैर्युक्तो बिभ्रद्श्रियमनुत्तमा तां नगै विविधै दुष्टां सर्वपुष्पफलोपगैः तदा पुष्करिणीभिश्च नानापुष्पवशोभिधां सदा मत्तैश्च वेगैः विचित्रां परमाद्भुतैः मृगैश्च विविधैः विधां दृष्टिमनोहरैः वीतिः सम्प्रेक्ष्यमाणश्च मणिकाञ्जनतोरणा नानामृगगणाकीर्णां फलैः प्रपतितैः वृद्धाम् अशोकवनिकामेव प्राविशत् सन्ततद्रुमां गणाः शतमात्रं तु तं व्रजन्तमनुव्रजन् महेन्द्रमिव पौलस्त्यां देवगन्धर्वयोषितः दीपिका काञ्चनीः काचिद् जगृहुः तत्र योषिता बालविजनहस्ता च तालवन्दानि चापरा काञ्चनैश्चैव भृङ्गारैः जगृहुः सलिलमग्रतमण्डलाग्राभ्रसीश्चैव गृह्यान्याः पृष्ठतो ययुः काचित् रत्नमयीं पात्रीं पूर्णां पानस्य भ्राजतीं दक्षिणेनैव तदा जग्राह पाणिना राजहंस प्रदीकाशं छत्रं पूर्णशशिप्रभं सौवर्णदण्डमपरा गृहीत्वा पृष्ठतो यो
दपरीताच्यो रावणस्योत्तमस्त्रियानुजग्मुः पतिं वीराघनं विद्युल्लता इव व्याविद्धहारकेयूरः समामृदितवर्णकः समागतकेशादः सस्वेद वदनास्तथा गूर्णन्त्यो मदाशेषेण निद्रया च शुभानना स्वेदक्लिष्टाङ्गकुसुमाः समाल्याकुलमूर्धजाः प्रयान्तं नैर्हृतपतिं नार्यो मदिरलोचनः बहुमाना च कामा च प्रियभार्यास्तमन्वयो स च कामपराधीनः पतिहिता सा महाबला सीता सक्तमना मन्दो मन्दाञ्जितगतिर्बभौ ततः काञ्चिनीनादं च नूपुराणां च निस्वनं शुष्टाव परमस्त्रीणां कपिर्मारुतनन्दन तं च प्रतिमकर्माणम् अचिन्त्य बलपौरुषं द्वारदेशमनुप्राप्तं ददर्श हनुमान् कवि दीपिकाभिः अनेकाभिः समन्दानवभासितं गन्धतैलावसिक्ताभिः ध्रियमाणाभिरग्रतः कामदर्पमदैर्युक्तं जिह्मताम्रायतेक्षण समक्षमिव कन्दर्पम् अपविद्ध शरासनं मतीतामृतपेनाभमरजो वस्त्रमुत्तमम् सुपुष्पमवकर्षणं विमुक्तं सक्तमङ्गले तं पत्रविटपेलीनः पत्रपुष्पशताविधः समीपमुपसङ्कृतं विसङ्क्रान्तं विज्ञातुपचक्रमे अवेक्षमाणस्तु तदा ददर्श कपिकुञ्जररूपयौवनसम्पन्ना रावणस्य वरस्त्रियताभिः परिविदो राजा सुरूपाभिः महायशः तन्मृगद्विजसङ्गुष्टं प्रविष्टः प्रमदावनं क्षीभो विचित्राभरणः शङ्कुकर्णो महाबल तेन विष्टवः सपुत्रः स दृष्टो राक्षसानिव यदः परमनारिभिः ताराभिरिव चन्द्रमः तं दर्शमातेजाः तेजोवन्दमागभि रावणोऽय महाबहुः इति सञ्चिन्त्य वानर सोऽयमेव पुराशेते पुरमध्ये गृहोत्तमेव प्लुतो महातेजा हनुमान् मारुतात्मजः सततापि उग्रतेजाः स निर्दोतस्तस्य तेजसा पत्रे गुहान्तरे सक्तो मदिमान् समृतो भवत् स ताम् असितकेशादा शुश्रोणीं संहदस्तनीं दिदिर्चुः असितापाङ्गीम् उपावर्तत रावण राशि श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे 18 सर्ग जानकीकाण्डस्मरणं जय जय राम राम हनुमत भगवान की जय। सद्गुरुनाथ महाराज की जय। हरे राम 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 हरे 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 कृष्ण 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 हरे हरे। एकोनविंश सर्गः तस्मिन्नेव तदकाले राजपुत्री त्वनिन्दिता रूपयौवनसम्पन्नं भूषणोत्तमभूषितं ततो दृष्ट्वैव वैदेहीं रावणं राक्षसादीपं प्रावेपदवदारोह प्रवादे कदलीयला ऊरुभ्यामुदरं चाद्य बाहुभ्यां च पयोदर उपविष्टां विशालाक्षीरुदती वरवर्णिनी दशग्रीवस्तु वैदेहीं रक्षितां राक्षसी गणैः ददर्श दीनां दुःखार्तां नामं सन्तामिवानवे असंवृतायामासीनां धरण्यां संशितवृतां छिन्नां प्रपतितां भूमौ शाखामिव वनस्पतेः मलमण्डनदिग्धागे मण्डनार्हा ममण्डना मृणाली पङ्कदिग्देव विभाति न विभाति च समीपं राजसिंहस्य रामस्य हृदात्मनः सङ्कल्पाय संयुक्तैः यान्तीमिव मनोरथैः शुष्यन्तीं रुदतीमेकां ध्यानशोकपरायणां दुःखस्यान्तमपश्यन्तीं राममनुवृतां वेष्टमानाम् अथाविष्टां पन्नगेन्द्रवधूमिव रूप्यमानां गृहेणेव रोहिणीं धूमकेतुना विट्टशीले कुले जाताम् आचारवती धार्मिके पुनः संस्कारमापन्नं जातामिव च दुष्कुले सन्नामिव महाकीर्तिं श्रद्धामिव विमानितां प्रज्ञामिव परिच्छिन्नाम् आशां प्रतिहतामिव आयतिमिव विध्वस्ताम् आज्ञां प्रतिहतामिव दीप्तामिव दिशं काले पूजाम् अपहतामिव पौर्णमासीमिव निश्यां तमोग्रस्तेन्दुमण्डलां पत्पिनीमिव विध्वस्तां मदशूरां च मूमिव प्रभामिव तमोध्वस्ताम् उपक्षीणाम् इवापगां वेदीमिव परामृष्टां शान्तामग्निशिखामिव उत्कृष्टपर्णकमलां वित्रासितविहङ्गमां हस्ते हस्तपरामृष्टाम् आकुलामिव पद्मिनीं पतिशोकातुरां शुष्कां नदीं विस्रावितामिव परयां रजयाहिनां कृष्णपक्षे निशामिव सुकुमारीं सुजाताङ्गीं रत्नगर्भगृहोचितां तप्यमानामिवोष्णेन मृणालीम् अचिरोद्धृतां गृहीतमालितां स्तम्भे यूतपेन विनाकृतां विश्वसन्तीं सुदुःखातां गजराजवधूमिव एकया दीर्घया वेण्या शोभमानामयत्नतः नीलया नीरदापाये वनराजा महिमिव उपवासेन शोकेन ध्यानेन शभयेन च परिच्छिन्नां कृष्णां अल्पाहारां तपोधनाम् आयाचमानां दुःखातां प्राञ्जलिं देवतामिव भावेन रघुमुख्यस्य दशग्रीवपराभवं समीक्षमाणां रुदतीमनिन्दितां सुपक्ष्मताम्रायत शुक्ललोचनाम् अनुवृतां राममतीव मैथिलीं प्रलोभयामास वधाय रावणः। त्याशे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे 19 सर्ग जानकीकाण्डस्मरणं जय जय राम राम हनुमत भगवान की जय। सद्गुरुनाथ महाराज की जय। हरे राम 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 हरे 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 कृष्ण कृष्ण हरे हरे।
विंशः सर्गः सतां प्रवृत्तां दीनां निरानन्दां तपस्विनीं साकारैर् मधुरैर्वाक्यैः इन्द्रदर्शयद रावणः मां दृष्ट्वा नागनासुरो गुहमानास्तनोदरम् अदर्शनमिवात्मानं भयानेतुं त्वमिच्छसि कामयित्वा विशालाक्षि बहुमन्यस्व मां प्रिये सर्वागुणसम्पन्ने सर्वलोकमनोहरे नेह किञ्चिन्मनुष्या वा राक्षसा कामरूपिण सर्पतु ते सिद्धे भयं मत्तसमुचितां स्वधर्मो रक्षसाम्बिरु सर्वदैव न संशयः गमनं वा परस्त्रीणां हरणं सम्प्रमत्य वा एवं चैव मकामां त्वां न च स्पृक्षामि मैथिली कामं कामशरीरे मे था कामं प्रवर्ततां देवी नेह भयं कार्य मयि विश्वसि प्रिय प्रणयस्वचत्वेन मयि बम्बुशोकलालसाय गविण्यदश्चय्याः ध्यानं मलिनमम्बरम् अस्तानेऽप्युपवासश्च नैतान्योपैकानि ते विचित्राणि च माल्यानि चन्दनानि गुरूणि च विविधानि च वासांसि दिव्यान्याभरणानि च महाराणि च पानानि शयनान्यासनानि च इदं नृत्यं च वाद्यं च लभमां प्राप्य मैथिली श्रीरत्नमसि मयिवम्बु कुरु गात्रेषु घोषणं मां प्राप्ये कथं वा स्यात् त्वमनर्हा सुविग्रहे इदं ते चारु सञ्जातं यौवनं यदि वर्तते यदीदं पुनर्नैदि स्रोतस्रोतस्विनामिव त्वां कृत्वो परतो मन्यरूपकर्ता स विश्वगति नहि रूपोपमा ह्यन्यातवासी शुभदर्शने त्वां समासाद्य वैदेहि रूपयौवनशालिनी क पुनर्नातिवर्तेत साक्षादपि पितामह यद्यत् पश्यामि ते गात्रं शीतांशु सदृशानि तस्मिन् प्रतुष्टोणि चक्षुर्मम निबद्धने भव मैथिली भार्या मे मोहमेदं विसर्ज्य बह्वीनाम् उत्तमस्त्रीणां ममाग्रमहिषी भव लोकेभ्यो यानि रत्नानि सम्प्रमत्याहितानि मे तानि देवेरु सर्वाणि राज्यं चैव ददामि ते विजित्य पृथिवीं सर्वां नानानगरमालिनीं जनकाय प्रदास्यामि तव हेतोर्विलासिनी ने पश्यामि लोकेनं यो मे प्रतिबलो भवेत् पश्य मे सुमहद्वीत्यम् अप्रतिद्वन्द्वमाहवे असक्त संयुगे भग्नः मया विमुक्तिदध्वजाः शक्ता प्रत्यनीकेषु स्थातुं मम सुरासुर इच्छमां क्रेता मध्य प्रतिकर्म तवोत्तमं सुप्रभाण्यवसज्जन्तां तवाङ्गे भूषणानि हि साधु पश्यामि ते रूपं सुयुक्तं प्रतिकर्मणा प्रतिकर्माभिसंयुक्ता दाक्षिण्येन वरानने भुङ्क्ष भोगान् यथा कामं पिब भीरुरमस्व च यथेष्टं च प्रयच्छत्वं पृथिवीं वा धनानि च ललस्वमयि विस्रब्धा दृष्टमाज्ञापयस्व च मत्प्रसादाललन्त्याश्च ललतां बान्धवस्तव रुद्धिं ममानुपश्य त्वं श्रियं भद्रे यशस्विनि किं करिष्यसि रामेण सुभगे चिरवासान् निक्षिप्तविजयो रामो गतः श्रीवनगोचर रतिस्तण्डिलशायि च शङ्गे जीवति वा न वा न हि वैदेही रामस्त्वं द्रष्टुं वाप्युपलभ्यते पुरो बलाकैः असितैः मेघज्योत्स्नामिवावृतं न चापि मम हस्तात् त्वां प्राप्तुमर्हति राघव रण्डकशुभकीर्तिमिन्द्रहस्त गदामिव चारुस्मृते चारुदधि चारुनेत्रे विलासिनी मनोहरसि मे बिरु सुपर्णपन्नगम्यदा हृष्टकौशेयवसनां तन्वीमप्यनलङ्कदा त्वां दृष्ट्वा स्वेषु दारेषु रतिं नोपलभाम्यहम् अन्धपुरनिवासिन्यस्त्रे सर्वगुणान्विता यावत्यो मम सर्वासामैश्वर्यं गुरुजानकी मम ह्यसितकेशान्ते त्रैलोक्या प्रवरस्त्रियः तास्त्वां परिचरिष्यन्ति श्रियमप्सरसो यदा यानि वैष्णवणे सुब्रूरत्नानि च धनानि च तानि लोकां च शुश्रोणि मया भुङ्क्ष्व यदा सुखम् न रामस्तपसा देवी न बलेन च विक्रमैः न धनेन मया तुल्यस्तेजसा यशसा पिब विहर रमस्व भुङ्क्ष्व भोगान् धननिचयं प्रदिशामि मेदिनीं च मयि ललललने यथा सुखं त्वं त्वयि च समेत्य ललन्दुबान्धवास्ते कुसुमिततरुजालसन्दतानि भ्रमरयुतानि समुद्रतीरजानि कनकविमलहारभूषिताङ्गी विहरमया सह भीरुकाननानि इत्यादि श्रीमद् रामायणे वाल्मीकिआदिकविसुन्दरकाण्डे विंशः सर्गः जानकी कांड स्मरणं जय जय राम राम हनुमत भगवान की जय सद्गुरुनाथ महाराज की जय हरे राम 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 हरे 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 कृष्ण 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 हरे हरे।